उत्कलप्रदेश संस्कृत संस्थान पक्षतः अहं शशिकान्तः इतोपि मम प्रशिक्षकगणः सर्वेषाम् अत्र स्वागतं करोमि। यथा अस्माकं परंपरा, यथा प्रतिष्ठा, वयं किमपि शुभं कार्यं कुर्मः तस्मात् शुभात् कार्यात् पूर्वं किमपि मङ्गलाचरणेन केनचित् तस्य इतोपि आनन्दस्य अनुभूतिः जायमाना भवति। वयमपि वैदिक मङ्गलाचरणात् एतस्य कार्यक्रमस्य शुभारम्भं करिष्यामः। वैदिक मङ्गलाचरणाय अहं सर्वप्रथमं गुरुकुल गुजराततः अस्माकम् अत्र कश्चित् समूहः वर्तते, सः वैदिक मङ्गलाचरणं करोति। हरे ओम वृषण उर्मेरा से राष्ट्रम में देहि स्वाहा। वृषण उर्मेरा से राष्ट्रम मुख में दे का से नो से राष्ट्रम में स्वाहा। से राष्ट्रम मुख में देहे राजन्तमज्जवराणां गोपा मृतस्य दे देवीं वेदमे इमामे अघन इष्टकारे नवः सन्तवेका शतं सहस्रं चायोतं शनियोतं कश्च परार्धश्चैतामे अगन इष्टकामे नवः सन्तवमुत्तरा मुखमिल्लोके। हरे ओम। जय गुरुदेव, नमो नमः। बहु धन्यवादः एतस्मै समूहाय। एषः ध्वनिः यदा अस्माकं कर्णविवरं प्रति गच्छति तदा वयमपि तां परम्पराम् अनुसरामः स्म, यथा अस्माकं पूर्वजाः जीवन्ति स्म। पुनः लौकिक मङ्गलाचरणाय शुभं शर्मा महोदय, अहं तस्मै महोदयाय निवेदयामि आगत्य लौकिक मङ्गलाचरणं कुर्यात्। शुभम महोदय उपस्थिता वा? नास्ति। आरम्भः जातः एव अस्ति। अतः यथा अस्माकं द्वितीय सत्रस्य प्रप्रथमं भवति सरस्वती वन्दनं। वयमपि अस्मात् सत्रात् पूर्वम् इत्युक्ते आरम्भे एव सरस्वती वन्दनां कुर्मः। सरस्वती वन्दनायै निवेदयामि साधना सिंह महोदयाय। सा आगच्छति, सरस्वती वन्दनां करोति। जी सर। या कुन्दी चित्रम् उद्घाट्य यदि भवितुं शक्यते। शुरू करें? वीडियो ऑन भवितुं शक्नोति? तुषारहार्धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शंकर प्रभृतिभिः देवैः सदा वन्दिता सा मां
परमा आद्यां जगद्व्यापिनी वीणा पुस्तकधारिणीं मखयताम् जाड्यान्धिकारापहाम् हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। बहुत सुंदर भगिनी, महान धन्यवादः। यथा अस्माकं प्रतिसत्रं संस्थानगीतिका भवति, अत्रापि अस्मिन् सत्रे अपि च वयं संस्थानगीतिकां गायामः। संस्थानगीतिकायै अहं निवेदयामि लक्ष्मी गुप्ता महोदयाय। लक्ष्मी गुप्ता महोदया आगच्छति, संस्थानगीतिकां करोति। नास्ति? अमित महोदय नास्ति वा? हरि ओम। लक्ष्मी गुप्ता अस्ति वा? हाँ, लक्ष्मी गुप्ता एव अस्ति। आम् अस्ति, सा तु अस्ति, किन्तु न वदति, न जाने अस्ति सा। अस्तु, क्षम्यतां महोदय। श्रुतिसार भार विचार हारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेत जयतु भुवि उत्तर प्रदेशमद्भुतम् वसुधादि कवि कमनीय रचना सारकं गुडिमन्दिरं भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापं दर्शयत् कवि संस्कृतं संस्थानमेत जयतु भुवि उत्तर प्रदेशमद्भुतम् प्राकृत कवित्व विकासकं मृदुपालिकाव्य विभावकम् पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनं लौकिकं बुद्ध भावितं संस्थानमेत जयतु भुवि उत्तर प्रदेशमद्भुतम् योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकं निद्रानिमीलित चक्षुषां द्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भीति नवीन कवि गुण शोधकम्
संस्थानमेता जयतु भुवि उत्तरप्रदेशमद्भुतम् संस्थानमेता जयतु भुवि उत्तरप्रदेशमद्भुतम्। धन्यवाद महोदय। बहु महोदय धन्यवादः। फलानां राजा भवति आम्रः, किन्तु इदानीम् आम्राणां समयः गतः अस्ति, तथापि कोकिल कण्ठेन कोकिल ध्वनि श्रूयमाणः अस्ति अस्मिन् सत्रे। बहु महान् धन्यवादः भगिनी। अग्रे यथा अस्माकं गृहं प्रति कश्चित् अतिथि आगच्छति, वयं तस्य स्वागताय बहु किमपि कुर्मः, किन्तु एषा तकनीकी व्यवस्था अस्ति, अत्र वयम् अधिकं किमपि कर्तुं न शक्नुमः, किन्तु वागपुष्पैः स्वागतार्थं श्री श्री गुरुकुल बोध गया विहारतः यः समूहः उपस्थितः अस्ति अत्र, अहं तस्मै समूहाय निवेदयामि, सः समूहः आगच्छति, स्वागत गीतं गायति। आं महोदय, सर्वेभ्यः नमो नमः। अहं सर्वे गुरुकुलस्य छात्राः एकं स्वागत गीतं गायामि। हे महाशय हे गुणाशय स्वागतं हे स्वागतं। हे महाशय हे गुणाशय स्वागतं ते स्वागतं। दीजना सुजना जना स्वागतं ते स्वागतं। हे महाशय हे गुणाशय स्वागतं ते स्वागतं। भवनमतिशय सुन्दरं संस्थितं सुतलं नमे विपिनशौरभवहितमतिशय काशकुशकलितं तलम् आगतानां विनतलीनं व्यवहरामसु स्वागतम्। हे महाशय हे गुणाशय स्वागतं ते स्वागतम्। हे महाशय हे गुणाशय स्वागतं ते स्वागतम्। कलितरागसुरागरञ्जित मधुररचना संस्कृतं श्रद्धया श्रितनाटवल्लभ पूर्णहेते स्वागतम्। हे महाशय हे गुणाशय स्वागतं ते स्वागतम्। हे महाशय हे गुणाशय स्वागतं ते स्वागतम्। नमो नमः। एतस्मै समूहाय बहु धन्यवादः। यदा अस्माकं गृहं प्रति अतिथि आगच्छति, तदा यदि मातृपक्षतः भवति अथवा माता परिचयं कारयति, पितृपक्षतः भवति पिता परिचयं कारयति, अतः इदानीं संस्थान पक्षतः अस्माकम् अतिथिः अस्ति, अतः परिचयं कर्तुं कारयितुं
अहं निवेदयामि लल्लन् बाबू मौर्य अस्माकस्तु एकः प्रशिक्षकः महोदयः अस्ति। अहं तस्मै महोदय निवेदयामि आगत्य अतिथिपरिचयं कारयतु। सर्वेभ्यो नमो नमः। अतिथिदेवो भव इति शास्त्रवचनानुसृत्य इदानीम् अहम् अतिथिपरिचय कारयितुं निर्दिष्टोऽस्मि। अद्य महत् सौभाग्यस्य विषयः अस्ति यद् अद्य अस्माकं विशिष्टं दिनमस्ति। उत्तरप्रदेश संस्कृत संस्थानेन सञ्चालितानां कक्षाणाम् अद्य प्रेरणासत्रमस्ति। अद्यतन प्रेरणासत्रे मुख्य अतिथिरूपेण काशी हिंदू विश्वविद्यालयस्य सहायकाचार्यः श्रीमन्तः डॉक्टर प्रदीप कुमार महाभागाः अस्माकं मध्ये विराजमानाः सन्ति। एते महाभागाः काशी हिंदू विश्वविद्यालयतः एव शिक्षां प्राप्य तत्रैव संस्कृत विभागे सहायकाचार्यपदम् अलङ्कुर्वन् सन्ति। महोदयोऽयम् अखिल भारतीय संस्कृत भारत्याः अध्यक्ष श्रीमतानां डॉक्टर गोपबंधु मिश्र महाभागस्य प्रिय शिष्यः अस्ति। महोदयस्य 3 पुस्तकानि अपि प्रकाशितानि सन्ति। एते महोदयः बहुवारं संस्कृत नाटकेषु अभिनयमपि कृतवन्तः। केवलम् अभिनयमेव न, तत्र बहुविधि लेखनकार्यमपि कृतवन्तः। अहम् अल्पज्ञोऽस्मि, अधिकं प्रशंसां किं करोमि। महोदयः तु साक्षात् मातृ सरस्वत्याः वरदपुत्रः एव। महोदयस्य प्रशंसा तु सूर्यस्य कृते दीपदर्शनमेव भविष्यति। अतः अहं संक्षिप्तरूपेण परिचयं कृत्वा विरमयामि। सर्वेभ्यो नमो नमः। धन्यवादः महोदयाय। अस्माकं संस्थाने बहुविधानि कार्याणि प्रचलन्ति। तेषां कार्याणां परिचयार्थं स्वागतभाषणाय अहं समन्वयक दिव्यरंजन महोदयाय निवेदयामि। महोदय आगत्य स्वागतभाषणं करोतु। हरि ओम। वंदे संस्कृत मातरम। महोदयं हर्षस्य विषयः यत् उत्तर प्रदेश संस्कृत संस्थानेन संचालिताया संभाषण कक्षाया अंतर्गतम् अद्य भगवत कृपया प्रेरणा सत्रम् आयोज्यते। एतादृशं सौभाग्यं नूनमेव ईशकृपया एव संभवति। तदन्तर्गतं पुनश्च अद्य अस्माकं मध्ये ये प्रेरकाः उपस्थिताः सन्ति, येषां वयं समेपि मार्गदर्शनं प्राप्स्यामः। श्रीमन्तः श्रद्धेय डॉक्टर प्रदीप कुमार महोदयाः स्व दिनचर्यातः व्यस्त कार्यक्रमेभ्यः समयं निष्कास्य अस्मान् सर्वान् च प्रेरयितुम् अत्र उपस्थिताः सन्ति। तेषाम् अहम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। अत्र अस्माकं संस्थानस्य ये केऽपि च अधिकारिणः उपस्थिताः सन्ति, येषां मार्गदर्शनेन एताः कक्षाः सञ्चाल्यन्ते, तेषामपि हार्दं स्वागतं व्याहरामि। अथ च ये निरन्तरं परिश्रमशीलाः वर्तन्ते, अस्माकं समेपि विद्वांसः संस्कृतमातुः सेवकाः आदरणीयाः प्रशिक्षकाः, येषां सतत परिश्रमेण
एताः कक्षाः सञ्चाल्यन्ते, एतादृशं सत्रं च आयोज्यते, तेषां समेषामपि स्वागतम्। पुनश्च ये एतादृशाणां सत्राणां वा कक्षाणां वा मूलभूताः यान् विना एतेषां सर्वेषामपि कल्पना अपि न भवितुम् अर्हति, न कर्तुं शक्यते, तादृशाः अस्माकं समेऽपि सरस्वती साधनतत्पराः प्रेयांशः छात्राः, तेषां समेषामपि अहं संस्थानपक्षतः हार्दं स्वागतं व्याहरामि। प्रायशः अहं मन्ये भवन्तः समेऽपि संस्कृतसंस्थानेन सुपरिचिताः। पुनरपि कदाचित् किमपि विस्मरणं न स्यात् वा अवशिष्टं न स्यात्, अतः किञ्चित् अहं संस्थानस्य कार्यवृत्तं वा उद्देश्यं वा अहम् अत्र वर्णयामि। उत्तर प्रदेश संस्कृत संस्थानम् 1976 तमे वर्षे अस्य स्थापना जाता आसीत्। तत्र मुख्यम् उद्देश्यम् एकमेव लक्ष्यं यत् संस्कृतभाषायाः विकासः अथवा कथयितुं शक्यते तदनन्तरं गते ये ग्रन्थाः सन्ति तेषां समेषां संरक्षणं, भाषायाः संरक्षणं, इयं भाषा कथम् अस्माकं देशस्य वा सम्पूर्ण विश्वस्य जनभाषा भवेत्, एतादृशं लक्ष्यम् आधृत्य संस्थानं सर्वदैव कार्याणि करोति। तेषु मुख्यं कार्यं वा मुख्या योजना इयमेव अस्ति, यत्र भवन्तः समेऽपि उपस्थिताः वर्तन्ते, या योजनया भवन्तः समेऽपि लाभान्विताः भवन्ति। अस्माकं संस्कृतसम्भाषणकक्षा, इयं कक्षा द्विधा सञ्चाल्यते, अत्र ऑनलाइन माध्यमेन अथ च अपरया योजनया गृहे गृहे संस्कृतम् इति नाम्ना ऑफलाइन माध्यमेन विद्यालयेषु तत्र संस्कृतसम्भाषणं शिक्ष्यते। पुनश्च अस्माकं यथा मया उक्तं संस्कृतग्रन्थाः सुरक्षिताः भवेयुः, जनसामान्येषु ग्रन्थानां विषयाः गच्छेयुः। एतदर्थं तत्र काश्चन कक्षाः सञ्चाल्यन्ते यत्र संस्कृतग्रन्थानां माध्यमेन ज्ञानं प्रतीयते। यथा योगप्रशिक्षणं केवलम् आसनादिकं न, अपितु ग्रन्थमाध्यमेन अस्माकं योगशिक्षा, योगविद्या च तत्र शिक्ष्यते। ज्योतिष, पौरोहित्य, कर्मकाण्ड इत्यादिकम् एतादृश्यः बह्व्यः कक्षाः सञ्चाल्यन्ते। पुनश्च ये छात्राः संस्कृतविषयं स्वीकृत्य यूपीएससी परीक्षां लिखितुम् इच्छन्ति, तेषां कृते अपि अत्र कक्षायाः व्यवस्था वर्तते। तत्र प्रमुखम् एतत्, सर्वापि कक्षाः निःशुल्कतया अत्र सञ्चाल्यन्ते। संस्थानमाध्यमेन समेषाम् अपि प्रकल्पानां कृते निःशुल्कव्यवस्था कृता वर्तते। एताः कक्षाः अतिरिच्य तत्र संस्थानमाध्यमेन आवर्षं बहुत्र गोष्ठ्यः, संस्कृतसम्मेलनानि, छात्रान् प्रोत्साहितुं तत्र प्रतियोगिताः, पुनश्च केचन तादृशाः कार्यक्रमाः ये संस्कृत आधारिताः भवेयुः, गुरूणां सम्मानम्, अथ च ये संस्कृत ग्रन्थलेखकाः सन्ति तेभ्यः पुरस्कार प्रदानं, तेषां सम्मानम्, एतादृशानि अनेकानि कार्याणि संस्थानपक्षतः क्रियते। अतः अहं भवन्तः प्रति निवेदयामि यत् भवतां समेषां सहयोग सदैव संस्थानेन सह भवतु, येन संस्थानं नूनमेव स्वलक्ष्यं प्रति कार्यं कुर्वन्
अग्रेपि गमिष्यति अथ च लक्ष्य प्राप्ति अपि भविष्यति। पुनरेकवारं सर्वेषां संस्थानपक्षतः स्वागतं व्याहरन् स्वां गिरां विरमामि। धन्यवादः। महोदय भूरिशः धन्यवादः, कोटिशः धन्यवादः। अस्माकं संस्थान पक्षतः याः ऑनलाइन कक्षाः इदानीं सञ्चाल्यन्ते तासु कक्षासु किं किं भवति, जनानां किम् औचित्यम् आगत्य कथं तेषां मनांसि परिवर्तितानि भवन्ति, इदं वयं सर्वम् अनुभवकथनद्वारा शृणुमः। अहं सर्वप्रथमं विजयकुमार महोदयाय निवेदयामि, महोदयः आगत्य स्वस्य अनुभवकथनं वदति। वागर्थाविव सम्पृक्तः वागर्थप्रतिपत्ते जगतः पितरो वन्दे पार्वती परमेश्वरः। विजय महोदय स्व वीडियो ऑन करोति वा चित्रं? आं सम्यक्। अत्र उपस्थितेभ्यः सर्वेभ्यः विद्युज्जनेभ्यः सादरं नमस्कारः। अहं विजयप्रसादः उत्तराखण्डतः। अस्य संस्थानस्य विषये मम मित्रं मन्त्रिमहोदय उक्तवान् यत् एतत् संस्थानं संस्कृतस्य संरक्षणार्थं संवर्धनार्थं च दृढसङ्कल्पितम् अस्ति। उत्तरप्रदेशस्य यशस्वी मुख्यमंत्री महोदयस्य अथक प्रयासेन एवं च संस्थानस्य सर्वेभ्यो गुरुजनेभ्यः बहवः जनाः लाभान्विताः भवन्ति। अहं हृदयेन सर्वेभ्यः गुरुवर्येभ्यः हार्दं धन्यवादं ददामि। तथा च आशामहे यत् एवं प्रकारेणैव अस्माकं मातृभाषा संस्कृतस्य संरक्षणं संवर्धनं च भवेत्। धन्यवादः। जयतु भारती, जयतु संस्कृतम्। महोदय म्यूट् अस्ति, शशिकान्त महोदय म्यूट् अस्ति भवतः। महोदय धन्यवादः। अस्मिन्नेव क्रमे अहं भूमिका भगिनी निवेदयामि, सा आगत्य स्वस्य अनुभवकथनं वदति। नास्ति रेखा तिवारी भगिनी निवेदयामि, सा आगत्य स्व अनुभवं वदति। आम गुरुजी, सर्वेभ्यो नमो नमः। सर्वगुरुजनाः। मम नाम रेखा तिवारी अस्ति। अहं महाराष्ट्रराज्ये मुम्बईनगरे निवसामि। अहं विद्यालये संस्कृतविषयः न पठितवती। यदा अहं पाठशालायाः विद्यार्थिनी आसं, मम संस्कृतस्य विषये बहु जिज्ञासा अभवत्। मम पिता श्लोकम् अवदत्। अहमपि पूजा अर्चना या श्लोकः संस्कृते ज्ञातवती। अहम् अन्तर्जालीय माध्यमेन संस्कृत संभाषण कक्षायाः संलग्ना अस्मि। गत सार्ध एक वर्षतः अहं संस्कृतं पठित स्म। अधुना अहं लघु लघु वाक्यानि सन्ति वदनीयं प्रयासम् अपि करोमि। संस्कृतस्य व्याकरणस्य विषयम् अपि ज्ञातवती। सः सा कुत्र कदा कति किं के कानि शत्रुप्रत्ययः कर्मणि कर्तरि भाववाच्ये प्रयोग विभक्ति विषये उपपद इत्यादि अहं पठितवती। मह्यं संस्कृतं बहु रोचते। संस्कृतं सरला मधुरा एवं प्राचीना वैज्ञानिकी भाषा अपि अस्ति। एषा वैज्ञानिक भाषा अपि अस्ति। अतएव मम संस्कृतस्य ज्ञान प्राप्तुं जिज्ञासा अभवत्। अद्य बहु आनन्देन अहं संस्कृतं लघु लघु वाक्यानि वक्तुं शक्नोमि। अतः मम विश्वासः अस्ति यदि अहं संस्कृतेन वक्तुं शक्नोमि तर्हि कोऽपि संस्कृतेन सम्भाषणं कर्तुं शक्नोति। यदा मम गृहे अतिथयः आगतवन्तः तदा अहं तैः सह संस्कृतस्य
विषये निश्चित रूपेण वार्तालापं करोमि। कथम् अहं सम्भाषणं करोमि, अहम् उदाहरणं ददामि। भवान् कथमस्ति? सम्यक् अस्ति? कुशलम् अस्ति? अत्र किमस्ति? आसन्दः अस्ति? भवान् उपविशतु, अहं जलम् आनयामि एव रूपेण। मम विश्वासः अस्ति शनैः शनैः संस्कृतरूपी वटवृक्षस्य शाखाः गृहे गृहे प्रसरस्यति व बालः बालः संस्कृतेन वदिष्यति। सम्पूर्ण भारतवर्षः संस्कृते वदिष्यन्ति। जयतु संस्कृतं, जयतु भारतं। धन्यवादः सर्वेभ्यो, नमो नमः। म्यूट् अस्ति महोदय। बहु धन्यवादः रेखा महोदय। बहु स्वल्पैः शब्दैः रेखा महोदया उक्तं कथं वयं सम्भाषणं दृढीकर्तुं शक्नुमः। अग्रे यस्य कालस्य यस्य क्षणस्य वयं सर्वे एव प्रतीक्षां कुर्मः स्म, स कालः इदानीम् आगतः अस्ति। अहमपि अधिकं न वदामि, अत्र साक्षात् अस्माकम् अतिथिमहोदयाय निवेदयामि। महोदय आगत्य तस्य प्रेरणावचोभिः अस्मान् प्रेरयति। या भगवती भारती भारते भातु सर्वथा तस्यै नमः। उत्तर प्रदेश संस्कृत संस्थानस्य निवेदकान् प्रशिक्षकान् प्रणम्य अहं सर्वान् छात्रान् छात्राश्च संबोध्य संस्कृतस्य उपरि कांश्चित् चर्चा करोमि। सर्वप्रथम अहं बहु प्रसन्नः अस्मि कि समयस्य पालनम् अत्र भवति। 8:30 वादने मम समयः, तो 8:30 एव एकनिमेष तत्र अत्र नास्ति। बहु धन्यवादाः। तु संस्कृतस्य उपरि काचित् चर्चा। सर्वप्रथमम् अहं संस्कृत इति शब्दस्य निर्माणं कीदृशः अभवत् अहं वदामि। व्यवहारे छात्राः किं कुर्वन्ति कि सम उपसर्गपूर्वकं क्री धातु अन्ते क्ता प्रत्ययोजनं कृत्वा संस्कृतशब्दस्य निर्माणं करोति। किन्तु एकः सूत्रमस्ति संपरिभ्यां करोतो भूषणे। संपरिभ्यां करोतो भूषणे इति सूत्रानुसारेण सम उपसर्गपूर्वकं क्री धातुं सुडागमः भविष्यति। क्री धातुं सुडागमः भवति। अनन्तरम् आद्यन्तौ टकितौ तु सुडागमः भवति, तो सम टुट् क्री क्त। अनन्तरम् आद्यन्तौ टकितौ इति सूत्रानुसारेण सुड् टकारस्य सुड् इत्येतस्य टकारस्य उकारस्य अन्ते क्त प्रत्ययस्य टकारस्य इति संज्ञा भवति। अनन्तरं तस्य लोपः सूत्रानुसारेण लोपः भवति। तो संस्कृत संस्कृत इति शब्दः प्राप्नोति। अतः परं संस्कृत तो संस्कृत इति शब्दः प्राप्नोति। तो संस्कृत भाषा अन्यस्मिन् देशेपि जनाः पठन्ति। पठनस्य कारणं किम्? कारणं ते जनाः अन्यस्मिन् देशस्य बहु भारतदेशस्य देशं विहाय अन्यस्मिन् देशे अपि संस्कृतप्रचारः, संस्कृतवार्ता, संस्कृतपठनं, संस्कृताभ्यासः, संस्कृतविश्वविद्यालयाः अपि सन्ति। तो ते चिन्तयन्ति, ते विचारयन्ति कि भारतवर्षे यत् संस्कृत माध्यमेन पठन पाठनं भवति, शिक्षार्चनं भवति, तो संस्कृत ग्रन्थे किम् अस्ति, किं कारणात् विकासशील भारतः विकसितं भवति। दाराशिकोः एक शाहजहाँ पुत्रस्य आसीत्।
ते शताधिक उपनिषद ग्रन्थस्य फारसी भाषायाम् अनुवादं कारितवान्। यदा अहं तस्य पुस्तकम् अवलोकनं करोमि तर्हि तत्र एकः शब्दः प्राप्नोति, किताबिन मक्नुनिन इति एतस्य अन्तर्गते यदा अहं पठामि तर्हि प्राप्नोति कि यद् उपनिषदम् अस्ति, उपनिषदस्य अनुवादः अस्ति फारसी भाषायां। कारणम् अस्माकं सर्वाः प्राचीनविद्याः कलाश्च अस्यामेव इत्युक्ते संस्कृतभाषायामेव उपनिबद्धाः। अतः तस्मिन् विषये प्राचीनसाहित्यज्ञानलाभाय नवीनसाहित्यसर्जनाय च संस्कृतस्य अध्ययनम् अनिवार्यम्। संस्कृतभाषायाः ज्ञानं विना भारतीयाः आत्मनः पुरातनम् इतिहासं, प्राचीनपरम्पराः, संस्कृतिं, ज्ञानविज्ञानादिकं च सम्यक् अधिगन्तुं न प्रभवन्ति। भाषाविज्ञानस्यापि दृष्ट्या अस्याः महत्त्वं निर्विवादम् अस्ति। एतत् साहाय्येन भारोपीय अवेस्ता लैटिन् प्रभृतीनां भाषाणां ज्ञानं सुगमं भवति। इत्थं च संस्कृतज्ञाने सति स्वल्प प्रयासेनैव बहूनां भाषाणां ज्ञानं लब्धुं शक्यते। विश्वसाहित्यस्य सर्वप्राचीनग्रन्थाः वेदाः संस्कृतभाषायामेव उपनिबद्धाः। वाल्मीकि, व्यासः, कालिदासः, भवभूतिः, पुराणप्रभृतयः महाकवयः अस्यामेव ग्रन्थान् लिखितवन्तः। संस्कृतमाध्यमेन एव ग्रन्थाः लिखितवन्तः। अतः परं हम अग्रे चलामः। संस्कृत विषये संस्कृतस्य अस्माकं भारतदेशे अहं जन्मं प्राप्य बहु गौरवम् अनुभवं करोमि। सर्वे अस्माकं देशे देवताः अपि कामनां कुर्वन्ति, कल्पनां कुर्वन्ति, गायन्ति देवाः किल गीतकानि, धन्यास्तु ते भारत भूमि भागे, स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषः सुरत्वात्। तो भारत देशं विहाय यदा अन्यस्मिन् देशस्य जनाः अन्यस्मिन् देशीयाः संस्कृतं पठन्ति, संस्कृतं वदन्ति, तत्र संस्कृत विश्वविद्यालयाः सन्ति और अन्यस्मिन् देशात् अस्माकं काशी हिंदू विश्वविद्यालये, भारतवर्षे काशी हिंदू विश्वविद्यालये आगत्य संस्कृतं पठति। तो अस्माकं देशे ये निवसन्ति, ये जन्मं प्राप्तवन्तः, ते तो बहु धन्याः सन्ति। तो देवाः गायन्ति, गीतं गायन्ति कि सः भारत भूमि धन्यः, तत्र स्वर्गस्य मोक्षस्य मार्गस्वरूपे भारतदेशे जन्मनि कामनां कुर्वन्ति इति। अतः परं प्रेरणारूपेण माम् आवाहनम् अभवत्। अस्मात् कारणात् अग्रे चलामः। वयं संस्कृतस्य अर्थः। यं पठित्वा जनाः संस्कारयुक्ताः भवन्ति सा संस्कृतभाषा। संस्कृतं पठित्वा संस्कारयुक्तः भवति। संस्कृतभाषा मोक्षप्रदायिनी भाषा अस्ति। संस्कृत इत्युक्ते संस्कारः। संस्कारः किं? लौकिकम् उदाहरणं ददामि छात्राणां कृते। यथा मन्दिरे गमनात् पूर्वं पादत्राणं बहिः स्थाप्य मन्दिरान्तर्गते दर्शनं कुर्वन्ति, तत्र पङ्क्तिबद्धाः भूत्वा दर्शनं करोति। एष किं? संस्कारः। संस्कारः केन माध्यमेन आयन्ति? संस्कृत अध्ययने, संस्कृत माध्यमेन आयन्ति। अनन्तरम् अतः परं विवाह प्रसंगे
सर्वं माङ्गलिकं कार्यं मङ्गलाचरणं सर्वं संस्कारमाध्यमेन भवति। तत्र यदा विवाह समये पिता कन्यायाः हस्तः वरस्य हस्ते ददाति, विपरीतं न करोति कि वरस्य हस्तः कन्यां ददाति, न, विपरीतं न। एषः अपि संस्कारः। संस्कारः किं? संस्कृतः केन माध्यमेन आयन्ति? संस्कृत अध्ययने, संस्कृत प्रचारे, संस्कृत पठने। भोजनकाले सर्वे जनाः पङ्क्तिबद्धाः भूत्वा पङ्क्तौ उपविश्य भोजनं कुर्वन्ति। तत्र परिवेषकाः अपि भवन्ति। तत्र वदति तण्डुलस्य ओदनस्य आवश्यकं, ललितिकम् आवश्यकं, किञ्चित् मरीचिकां ददातु, रोटिका सम्यक् नास्ति, एका रोटिका ददातु। तो संस्कृतमाध्यमेन एष किं? संस्कारः किं? केन माध्यमेन आयन्ति? संस्कृतमाध्यमेन, संस्कृत अध्ययने। तो संस्कृतः पठित्वा छात्रांश्च अभिवादनशीलाः अपि भवन्ति। अभिवादनशीलं न वदन्ति न, अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम्। तो अभिवादनशीलस्य इत्युक्ते आत्मानं विहाय श्रेष्ठजन, ये अग्रजाः सन्ति, वृद्धाः सन्ति, तेषाम् अभिवादनं करणीयम् और वृद्धानां सेवां कृत्वा ये छात्रांश्च कुर्वन्ति, ये जनाः कुर्वन्ति, तस्य चत्वारि वर्धन्ते आयु विद्या यश बलवर्धनं भवन्ति। तो एष अभिवादनं वृद्धानां सेवा केन माध्यमेन आयन्ति? एष संस्कारः संस्कृतमाध्यमेन। आहार निद्रा भय मैथुनं च समानमेतत् पशुभिर्नराणां धर्मो हि तेषामधिको विशेषो धर्मेण हीनाः पशुभिः समान। ये पशवः सन्ति, पशवः अपि भोजनं कुर्वन्ति, शयनं कुर्वन्ति, भीताः भवन्ति, मैथुनकार्यं कुर्वन्ति। मानवः अपि, मनुष्यः अपि, नरः अपि भोजनं कुर्वन्ति, शयनं कुर्वन्ति, भीताः भवन्ति, मैथुनकार्यं कुर्वन्ति। समानं भिन्नं किं? धर्मरूपगुणाः विशेषः अस्ति। मनुष्ये धर्मरूपगुणाः विशेषः। धर्मः किं? संस्कारः संस्कृतमाध्यमेन आयान्ति। धर्मः, यदा धर्मस्य विषये वदामि, धर्मः सर्वं संस्कृतस्य पर्यायः अस्ति। संस्कृतमाध्यमेन, संस्कारमाध्यमेन एव आयन्ति सर्वे। तो धर्मः किं? यदा गुरवः पाठयन्ति, अध्यापकः पाठयन्ति, छात्राः वारं केवलं सचलदूरवाणीं चालयन्ति, मनः कुत्रचित् न लगति, अन्यत्र मनः अस्ति, एष धर्मः नास्ति। यदा गुरवः पाठयन्ति तो संस्काररूपेण, सम्यक् रूपेण मनसि चित्तं स्थाप्य केवलं गुरोः अध्ययनं पाठनं भवेत्। एष धर्मः। सचलदूरवाणीं विहाय सर्वं बहु ध्यानेन ध्यानं भवेत्। एष धर्मः। अतः परं संस्कृत प्रयोगः कीदृशः सरलं भवति? मनसि चिन्ता भवति छात्रान् कि संस्कृत प्रयोगः, सर्वे संस्कृत प्रसारं कुर्वन्ति, वैदेशिकाः अपि आगच्छन्ति, संस्कृतं पठन्ति, संस्कृतेन पठन्ति। तो संस्कृत प्रयोगः कीदृशः सरलः भवति? संक्षिप्त रूपेण वदामि अहं। 10 लकाराः भवन्ति। 10 लकारेषु 5 लकारं स्वीकृत्य व्यवहारे, लोकव्यवहारे
संस्कृत व्यवहारं कुर्वन्ति। पञ्चलकाराः लट् लङ्ग लिट् लोट् विधिलिङ्। लकारेषु अपि लकारत्रयं स्वीकृत्य संस्कृत अधिकमपि सरलं भवेत्। लट् लकारः वर्तमानकालस्य प्रयोगे लट् लकारः भवति। यदा अहं पठामि, सः गच्छति, ते कार्यं कुर्वन्ति, ते दृढबहुबीजं खादन्ति, तो सरलमाध्यमेन। लिट् लकारः भविष्यत्कालः, सः गृहं गमिष्यन्ति, अहं पठिष्यामि, अहं ग्रन्थाः पठिष्यामि, एष लिट् लकारः। किन्तु लङ् लकारः यद् भवति अपठत् अपठताम् अपठन्, लङ् लकारः भवति भूतकालः। तो भूतकालस्य प्रयोगः अति सरलता कृते तवतु प्रत्ययः तवतु इति प्रत्ययस्य तवत् अवशिष्टः भवति। तो यदा कर्तृवाच्यस्य वाक्यम् अस्ति, तो कर्तृवाच्ये लङ् लकारस्य स्थाने तवतु प्रत्ययस्य प्रयोगः भवति। यदा मूल धातु गम गतवान्, पठ पठितवान्, हस हसितवान्, रुद रुदितवान्, एष तो भगवत इति शब्दानुसारेण रूपं भवति गतवान् गतवन्तौ गतवन्तः, पठितवान् पठितवन्तौ पठितवन्तः, हसितवान् हसितवन्तौ हसितवन्तः, अहं पठितवान् आवां पठितवन्तौ, वयं ग्रन्थाः पठितवन्तः। तो लाभः किं भविष्यति कि यदा लङ् लकारस्य प्रयोगः करिष्यन्ति छात्राः, तर्हि प्रथमा एकवचनं, द्विवचनं, बहुवचनस्य प्रयोगः, अपठत् अपठताम् अपठन्। मध्यम पुरुषे यदा गमिष्यति तर्हि मध्यम पुरुष वाक्यस्य शब्दरूपं प्रयोगं करिष्यन्ति। किन्तु तवतु प्रत्ययस्य प्रयोगं कृत्वा अहं पठितवान्, त्वं हसितवान्, सः गतवान्, सः आगतवान्, ते गतवन्तः, ते आगतवन्तः, सरलमाध्यमेन प्रयोगः भवितुं शक्नुवन्ति। अस्मात् कारणात् केवलं लकारत्रयं स्वीकृत्य लकारत्रयेषु अपि लङ् लकारं विहाय लङ् लकारस्य स्थाने तवतु प्रत्ययस्य प्रयोगं कृत्वा सरल संस्कृतं प्रयोगं कर्तुं शक्नुवन्ति भवन्तः। अतः परं लोकव्यवहारे संस्कृतस्य प्रयोगः कीदृशः? लोकव्यवहारे अस्माकं लक्ष्यः अस्ति कि लोकव्यवहारे सर्वे जनाः संस्कृतं व्यवहरन्ति, संस्कृतवार्ता कुर्युः। तो यथा आपणं गत्वा आपणिकेन सह संकेतमाध्यमेन भवन्तः वदिष्यन्ति आलुकं, पलाण्डुः, लशुनं, मरीचिका, ललितिकं, कुष्माण्डं स्पर्शं कृत्वा आलुकम् इति आलुकं स्पर्शं कृत्वा आपणिकेन सह वार्ता भवेत्। आलुकं कियत् रूप्यकं किलो परिमितमस्ति, पलाण्डुः सम्यक् नास्ति, स्पर्शं कृत्वा। तो ये आपणिकाः सन्ति, आपणिकः अस्ति, सः विचारं कुर्वन्ति, ते बोधयन्ति यत् आलुकं स्पर्शं कृत्वा आलू स्पर्शं कृत्वा वदति। तो आलू इति संस्कृतशब्दः आलुकं, प्याज स्पर्शं कृत्वा प्याज इति संस्कृतशब्दः पलाण्डुः, कुष्माण्ड कोहणा स्पर्शं करोति इति, अतः कोहणा इति संस्कृतशब्दः कुष्माण्डं, लशुनं, मरीचिका। तो आपणिका अपि संस्कृतस्य ज्ञानं करिष्यन्ति। इतः परं चायस्य आपणे वदेत् कृपया चायं ददातु, चायम् उष्णं नास्ति, अहं चायं चषके न स्वीकरोमि, षडावे ददातु। तो
चायम इत्युक्ते चाय, हिंदी माध्यमेन वदति चाय, कृपया चाय दीजिए, चाय। तो चायम, तो ये चाय विक्रेता अस्ति, ते अवगमिष्यन्ति, बोधयन्ति कि चायम इति शब्दः संस्कृतः, चाय हिंदी, चायम संस्कृतः, उष्णं गर्म, चषकः षडावः पूर्वा इति शब्दस्य ज्ञानं भविष्यति। तो येन माध्यमेन लोकव्यवहारे संस्कृतप्रयोगः कर्तुं शक्नुवन्ति भवन्तः। अतः परं महत्वपूर्णं वार्ता, प्रायः छात्राणां मध्ये एषा जिज्ञासा भवति यत् संस्कृतं पठित्वा व्यापारः प्राप्स्यन्ति न वा। अस्मिन् काले जीवनयापने बहु आवश्यकम् अस्ति। तो किं संस्कृतं पठित्वा व्यापारः प्राप्स्यन्ति न वा? संस्कृतेन पठित्वा अहं किं करिष्यामि, कुत्र गमिष्यामि, चरित्रनिर्माणः भविष्यति न वा? मनसि चिन्ता जायते, छात्राणां मध्ये एषा जिज्ञासा भवति। तो अहं वदामि कि पूर्वकालेपि संस्कृत माध्यमेन संस्कृते चरित्र निर्माणः आसीत्, वर्तमान कालेपि अस्ति, भविष्यत् कालेपि भविष्यति। चिन्ता मास्तु, सर्वेषु क्षेत्रेषु वृत्तिं कर्तुं शक्नुवन्ति भवन्तः। अहं वदामि, मां काश्यां 20 वर्षः भवति, मम पुरतः एव सहस्राणि छात्राश्च प्राथमिकविद्यालयेषु, विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु सर्वकारीयवृत्तिं प्राप्य जीवनं यापनं कुर्वन्ति। तो भवन्तः विचारं करिष्यन्ति कि अध्यापकाः एव भवितुं शक्नुवन्ति, न। अतः परम् अन्यम् उदाहरणं ददामि अहं। संस्कृतस्य द्वारा भवन्तः प्रशासनिकक्षेत्रेषु अपि गन्तुं शक्नुवन्ति, आरक्षकाः भवितुं शक्नुवन्ति, अधिकारिणः अपि, समीक्षाधिकारिणः अपि, सर्वं भवितुं शक्नुवन्ति भवन्तः। यदा एकम् उदाहरणं ददामि, आरक्षक इत्युक्ते पुलिस, संस्कृत माध्यमेन भवान् 10वीं कक्षाम् उत्तीर्णं कृतवान्, 12वीं कक्षा उत्तीर्णं कृतवान्, शास्त्री अपि कृतवान्, किन्तु यदा पुलिस भर्ती परीक्षा आवेदनं रिक्ति आगमिष्यति तर्हि भवन्तः अपि आवेदनं कर्तुं शक्नुवन्ति, आरक्षकाः अपि भवितुं शक्नुवन्ति, किञ्चित् सन्देहः नास्ति। दिव्यरञ्जन महोदयः अपि वदति कि सिविल सर्विसेस् कृते तत्र निःशुल्कं कक्षा चलति, तत्र सुविधा अस्ति। तो संस्कृते सर्वम् अस्ति। यथा पार्श्व स्थितम् उपनेत्रं धारकेण अप्रयुक्तम् अपि उपयोगी भवति, सर्वं प्रकाशितं भवति उपनेत्र माध्यमेन, तथा संस्कृतस्य द्वारा सर्वं प्रकाशितं भवति। संस्कृत भाषामिव संस्कृत भाषावद् अन्या भाषा न सन्ति। अस्मात् कारणात् संस्कृतस्य प्रचारः, संस्कृतेन व्यवहारः, आचारः भवेत्, तदापि सभ्यग्रामस्य, नगरस्य, प्रान्तस्य, देशस्य निर्माणं भवितुं शक्नुवन्ति। अन्ते अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्। अस्माकम् अतिथि महोदयाय कोटिशः भूरिशः च धन्यवादः। अस्मान् बोधितवन्तः। कार्यक्रमम् अग्रे वर्धयामः। धन्यवादज्ञापनाय अहं सत्यप्रकाश मिश्र महोदय आह्वयामि। महोदय आगत्य धन्यवादं ज्ञापयामि। महोदय भवतः माइक।
हरि ओम। सर्वेभ्यो नमो नमः। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अद्य अस्माकं महत् सौभाग्यं वर्तते यत् उत्तर प्रदेश संस्कृत संस्थान द्वारा संचालित ऑनलाइन संस्कृत संभाषण योजनांतर्गत प्रेरणा सत्रं प्रचलति। अस्माकं मध्ये मुख्य प्रेरकाः काशी हिंदू विश्वविद्यालयस्य सहायकाचार्यः डॉक्टर प्रदीप कुमार महोदयाः विराजन्ते। तेभ्यः महोदयेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। ये महोदयाः स्वव्यस्ततं समयं निष्कास्य अस्माकं कृते दत्तवन्तः, तेभ्यः बहु बहु धन्यवादाः। अत्र उत्तर प्रदेश संस्कृत संस्थानम् उत्तर प्रदेश सर्वकारस्य भाषा विभागाधीन स्वायत्तशासी संस्था वर्तते। कार्यकारी अध्यक्ष महोदयेभ्यः श्री जितेंद्र कुमार महोदयेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। अस्मत् संरक्षकेभ्यः निदेशक वर्येभ्यः श्री विनय श्रीवास्तव महोदयेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। येषां प्रेरणया एतत् सर्वं चलति। प्रशासनिक अधिकारिभ्यः अहं धन्यवादं विज्ञापयामि। पुनश्च येषां नेतृत्वे एतत् समग्रं संस्कृत संभाषण प्रशिक्षणं प्रचलति, तादृश श्री सुधिष्ठ महोदयेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। येषां निरंतर परिश्रमेण कुशल प्रबंधने एषा योजना प्रचलति, तादृशेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैथाड़ी महोदय, श्री दिव्यरंजन महोदय, सुश्री राधा शर्मा महोदय, एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। पुनश्च अस्मिन् कार्यक्रमे ये प्रशिक्षणीयः भागं गृहीतवन्तः, प्रतिभा प्रदर्शनं कृतवन्तः, तेभ्यः हार्दं धन्यवादं विज्ञापयामि। मया सह अत्र विद्वांसः प्रशिक्षकाः सन्ति, येषां साहाय्येन एतत् प्रेरणासत्रं प्रचलति। तेभ्यः शशिकांत महोदयाः, श्री लल्लन बाबू मौर्य, गणेश दत्त द्विवेदी महोदयाः, अमित सामवेदी महोदय, एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। अस्याः योजनायाः प्राणभूताः सन्ति सर्वे प्रशिक्षार्थिन्यः सर्वाः। तेभ्यः ताभ्यः च अहं हार्दं धन्यवादं विज्ञापयामि। अन्ये अपि गणमान्याः उपस्थिताः सन्ति, तेभ्यः सर्वेभ्यः हार्दं धन्यवादं विज्ञापयामि। पुनः पौनेन
सर्वेभ्यः बहु हार्दाः धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। डॉक्टर सत्यप्रकाश महोदयाय धन्यवादः। कार्यक्रमस्य अन्तिमे चरणे वयं विस्मः शान्तिमन्त्रेण कार्यक्रमस्य समाप्ति उत्तमतया भवेत्। अतः शान्तिमन्त्राय अहं निवेदयामि गणेश दत्त ज्योति महोदयाय। महोदय आगच्छतु शान्तिमन्त्रम्। अस्तु, धन्यवादाः। वस्तुतः महोदयानाम् उद्बोधनं वचनानि श्रुत्वा वयं सर्वेपि गद्गदाः प्रफुल्लिताः। एकं निवेदनमस्ति, यदा कदापि भवतः प्रवेशसमये भवेत् तदा अस्माकं बोधिसत्त्वे निश्चयेन भवन्तः आगच्छन्तु इति अस्माकं निवेदनमस्ति। अस्तु, वयं शान्तिमन्त्रेण समापयामः। नगरे नगरे ग्रामे ग्रामे विलसत् संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, छल छल कल कल प्रवहत दिश दिश पावन संस्कृति धारा। छल छल कल कल प्रवहत दिश दिश पावन संस्कृति धारा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादाः। एका सूचना अपि अस्ति। अस्माकं कक्षा यत् लिङ्गमाध्यमेन प्रतिदिनं भवति तद् लिङ्क् एव स्वारभ्य भविष्यति। एतद् लिङ्क् बौद्धिकसत्रस्य एव आसीत्, अतः बौद्धिकसत्रस्य लिङ्क् वयं अत्रैव समापयामः। तत्र यत् लिङ्क् अस्माकं पूर्वम् आसीत् कक्षायाः, तेन माध्यमेन एव वयं कक्षायाम् उपस्थिताः भविष्यामः। अस्तु, सर्वेभ्यो नमो नमः, धन्यवादाः। नमो नमः सर। नमो नमः महोदय। नमो नमः, नमो नमः, नमो नमः महोदय। नमो नमः महोदय। शुभरात्रि शुभरात्रि सर्वेभ्यः सर्वेभ्यः नमो नमः। नमः, धन्यवादः। नमो नमः महोदय। शुभरात्रि। धन्यवादः। अशोक कटारिया महोदय समस्तं धन्यवादाः महोदय। वन्दे मातरम्।